ॐ इदं विष्णुरभिचक्रमे त्रेधानि दधे पदम् समूढमस्य पाग्गुसूरे स्वाहा महायोगपीठे तटे भीमरथ्याम् वरं पुण्डरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठं तमानन्दकन्दम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजार्थे चरणकमलेभ्यो नमः। दिव्यचन्दनं समर्पयामि। श्रीखण्डं चन्दनं दिव्यं गण्डाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम्। चन्दनस्योपरि अक्षदान् समर्पयामि। अक्षन्नमी मदन्दह्यवप्रिया अधोगत अस्तोगत सुभवानवो विप्रानविष्ठयामति योजान्विन्द्रते हरि अक्षदान् समर्पयामि। अहिरिव भोगैः पर्येति बाहुञ्जाय हेतिं परिबाधमानः हस्तगणोऽभिषभावयोनान् विद्वान् उमागुसं परिपातु विषभतः। हरिद्रादिकुङ्कुमं सकलसौभाग्यद्रव्यं समर्पयामि। ऋतुकालोद्भवपुष्पं माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया हृतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। ऋतुकालोद्भवपुष्पं समर्पयामि। सायङ्काले उपहारनैवेद्यं निवेदयामि।